रक्षणाय मम रामलक्ष्मणा वग्रतः पति सदैव गच्छतां स नन्दः कवची खड्गी चापपानधरो युवा गच्छन्मनोरथान्नश्च रामः पातु स लक्ष्मणः रामो दशरथः शूरो लक्ष्मणानुचरो बली काकुस्तः पुरुषः पूर्णः कौसल्ययो रगोत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् प्रमेयपराक्रमम् इत्येतानि जपन्नित्यं मद्भक्त्या श्रद्धयान्वितः आश्वमेधादिकपुण्यं प्राप् सम्प्राप्नोति न संशयः रामं दुर्वादलशामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्देवे न ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुस्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं रावणं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायपते नमः श्रीराम राम रघुनन्दनराम राम राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणखरकश राम राम श्रीराम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रो वचसा गृणामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पूरतो मारुतिर्यस्यं तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये श्रीरामचन्द्रं शरणं प्रपद्ये